व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इत्यामुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने तत्र यूस्त्र्याख्यौ नदी इति सूत्रस्य भाष्यं सम्पन्नं जातम्। अद्य सूत्रं वर्तते षष्ठीयुक्तश्छन्दसि वा इति सूत्रमस्ति। एतत् सूत्रं तावत् घी-संज्ञायाः विधानं विदधाति। तस्य स्वरूपमस्ति तावत् यतोहि इतः पूर्वं पतिः समास एव इति सूत्रं वर्तते। तस्मात् पूर्वं तावत् यत् सूत्रमस्ति तद्वर्तते शेषौ घ्यसखि। शेषौ घ्यसखि इति सूत्रात् अत्र घी-संज्ञायाः अनुवर्तनं भवति। घी इत्यस्य यूस्त्र्याख्यो नदी इति सूत्रात् शेष इति पदेन च अत्र ह्रस्वस्य इकारस्य उकारस्य यद्यपि ग्रहणं शेषो घ्यसखि इत्यत्र भवति, किन्तु अत्र पतिसमास एव इत्यत्र पतिशब्दस्य अनुवर्तनं वर्तते। तस्मात् हेतोः एतस्य सूत्रस्य अर्थः भवति यत् षष्ठ्यन्तेन शब्देन युक्तः यः पतिशब्दः सः छन्दसि विकल्पेन घी-संज्ञकः भवति। तेन कुलुञ्चानां पतये नमः, कुलुञ्चानां पत्ये नमः इति रूपद्वयं सिद्ध्यति। अत्र कीदृशः विचारः भवति विशेषरूपेण तत्तावत् भाष्ये विचारितं वर्तते। अत्र भाष्यकारः कथयति षष्ठीयुक्तश्छन्दसि वा इत्यत्र षष्ठीयुक्तश्छन्दसि इति एकः योगः, वा इति अपरः योगः। वा इत्यत्र छन्दस् इत्यस्य अनुवृत्तिर्भवति। तेन छन्दसि अर्थात् वेदे सर्वे विधयः विकल्प्यन्ते एवं भाष्यकारेण अत्र साधितम्। किं भवति तदा किंच किमर्थम् अयं विषयः उपस्थापितः योगविभागरूपः भगवतः भाष्यकारेण तावदुच्यते। योगविभागः कर्तव्यः। अत्र अन्यः कश्चन विचारः नास्ति। पूर्वमेव विचारः वर्तते योगविभागः कर्तव्यः। अत्र योगविभागः इति वार्तिकं, तस्य व्याख्यानं योगविभागः कर्तव्यः। कीदृशः योगविभागः कर्तव्यः उच्यते षष्ठीयुक्तश्छन्दसि इति प्रथमः योगः। इत्यस्य अर्थः भवति षष्ठीयुक्तः प्रतिशब्दः छन्दसि घी-संज्ञो भवति। छन्दसि वेदे घी-संज्ञो भवति अर्थात् तस्य घी-संज्ञा भवति। तेन घी-संज्ञोद्देश्यं यत् कार्यं तत्सर्वमत्र प्रवर्तते। अत्र ततो वा अर्थात् वा इति योगः। तत्र वा इति योगे छन्दस् इत्यस्य अनुवृत्तिर्भवति।
तो वा छन्दसि सर्वे विधया भवन्ति, अर्थात छन्दसि वेदे सर्वे विधया तत्र वैकल्पिकाः भवन्ति, विकल्पेन कार्यं कुर्वन्ति। कुत्र किमर्थमत्र एतादृशः योगविभागः तत्रापि वा इति छन्दसि सर्वे विधयः विकल्प्यन्ते इति एवं रूपः यः अर्थात् तस्य वा इति योगविभागस्य कृतः वर्तते। किमर्थं कृतं वर्तते अम्योगः? भाष्यकारः कथयति व्यत्ययार्थं। केषां व्यत्ययः भवति? सुपां व्यत्ययः, तिङां व्यत्ययः, वर्णव्यत्ययः, लिङ्गव्यत्ययः, कालव्यत्ययः, पुरुषव्यत्ययः, आत्मनेपदव्यत्ययः, परस्मैपदव्यत्ययः, एते व्यत्ययाः भवन्ति वा छन्दसि लिखते। सुपां व्यत्ययः, तिङां व्यत्ययः, वर्णव्यत्ययः, लिङ्गव्यत्ययः, कालव्यत्ययः, पुरुषव्यत्ययः, आत्मनेपदव्यत्ययः, परस्मैपदव्यत्ययः। एतेषां कानि तानि उदाहरणानि यदर्थम् अत्र एवं विषयः अत्र उपस्थापितः। अत्र उच्यते सुपां व्यत्ययः पूर्वं वर्तते, तस्य उदाहरणं वर्तते युक्ता मातासीत् धुरिदक्षिणायाः। अत्र युक्ता माता आसीत् धुरिदक्षिणायाम् इति भवितव्यम्। अत्र सप्तमी विभक्तेः स्थितिरस्ति धुरिदक्षिणायाम्, किन्तु अत्र सप्तमी विभक्ति या वर्तते मिप् इति, तस्य स्थाने अत्र षष्ठी विभक्ति जाता, दक्षिणायाः इति जाता। अतएव अत्र उच्यते दक्षिणायाम् इति प्राप्ते। अत्र सुपः व्यत्ययः, अत्र सुप् प्रत्ययः। सुप् अत्र किं भवति? ङि इति भवति। दक्षिणाशब्दः अत्र स्त्रीलिङ्गत्वेन स्वीकृतः, अत्र तस्य स्थाने आम् इति स्यात्। याडाप इत्यनेन दक्षिणायाः दक्षिणायाम् इति तत्र याडाप इत्यनेन याडागमस्य दक्षिणायाम्। तो ङि इति स्थाने अत्र ङस्य विभक्ति दक्षिणायाः इति जाता। एवं अत्र सुपां व्यत्ययः। एवं तिङां व्यत्ययो अपि वर्तते। चशालं ये अश्वयूपाय तक्षति। तो चशालं ये इति कर्तरि तत्र बहुवचनं वर्तते, किन्तु तिङन्त प्रयोग यः वर्तते तत्र तक्षति इति वर्तते। कर्ता बहुवचनस्य वर्तते, क्रिया तत्र एकवचनान्ता वर्तते इति तु शोभनं नास्ति। तत्रापि वेदे कथम् अत्र तक्षति इति वचनं तक्षन्ति इति भवितव्यम्? उच्यते अत्रापि तिङ् व्यत्ययः। तक्षन्ति इत्यत्र झि इत्यस्थाने तिप् प्रत्ययः संजातः, किन्तु सो तिप् प्रत्ययः झि इति बहुवचनस्य अर्थं कथयति। अतः अत्र अर्थविधाने तत्र तक्षन्ति इत्येव तत्र अर्थः क्रियते, किन्तु उच्चारणं तक्षति इति क्रियते। अत्र झि इत्यस्थाने तिप् प्रत्ययः, तिप् तिङ् प्रत्ययः अत्र व्यत्ययेन संजातः। एवमेव तत्र वर्णव्यत्ययः, वर्णस्यापि व्यत्ययः भवति। एकस्य वर्णस्य स्थाने अन्यः वर्णः भवति। यथा त्रिष्टभुजः शुभितमुग्रवीरम्, अत्र शुभित इति भवति। अत्र हकारस्थाने भकारः, अत्र भकारः संजातः। तेन त्रिष्टुभुजः शुभितमुग्रवीरम्, सुहितम् इति प्राप्तम् आसीत्। हकारस्थाने भकारः संजातः। एवं लिङ्गव्यत्ययः अपि भवति। कुत्र भवति लिङ्गव्यत्ययः? उदाहरणमस्ति मधोर्गृह्णाति मधोस्तृप्ता इवासते। अत्र मधोः इति, पुल्लिङ्गे मधोः इति भवति, स्त्रीलिङ्गे मधुनः इति भवति।
अत्र नुमागमः हो जाएगा। तो अत्र नुमागमः नैव सञ्जातः, कथं मधुनः इति भवितव्यं, कथं मधोः इति। अत्रापि तत्र लिङ्गव्यत्ययः वर्तते। नपुंसकस्य स्थाने अत्र पुल्लिङ्गं भवति, तेन मधोः गृह्णाति मधोस्तृप्ता इवासते इति भवति। वस्तुतः अत्र मधुनो गृह्णाति तत्र मधुनस्तृप्ता इवासते एवं भवितव्यम्। एवं कालव्यत्ययः अपि भवति। अत्र कालव्यत्ययः यथा शो अग्नीन् आधास्यमानेन, अत्र लिट् लकारस्य प्रयोगः सञ्जातः। तत्रापि तत्र लिट् लकारे सति तत्र शानिच् प्रत्ययः सञ्जातः। आधास्यमानेन इति वर्तते, अग्नीन् आधास्यमानेन। श्वसोवेन यक्षमाणेन अत्रापि तथैव वर्तते, किन्तु वस्तुतः अत्र सामान्यभूतकालः, सामान्यभविष्यत्कालः, न तु तत्र अनद्यतर भविष्यत्कालः। किन्तु भवितव्यं किम्? यतोहि श्व इति शब्दस्य प्रयोगः वर्तते। श्व इत्यस्य प्रयोगस्य सत्वात् अत्र भविष्यत् अनद्यतनस्य स्थितिरस्ति। तस्मात् हेतोः अत्र किं भवितव्यं? श्व आधाता श्वयष्टा इति भवितव्यं। किन्तु अत्रापि अत्र कालव्यत्ययः भवति। सामान्य भविष्यत्कालस्य स्थाने अत्र अनद्यतन भविष्यत्कालस्य स्थितिर्जायते। नहीं, तत्र विपरीतम् अस्माभिः कृतं। तत्र क्षन्तव्यः जनः, तत्र सामान्य तत्र अनद्यतन भविष्यत्कालस्य स्थाने अत्र सामान्य भविष्यत्कालस्य स्थितिर्जायते। यत्र लुट् लकारस्य स्थितिः करणीया, तत्र किमस्ति? तत्र लिट् लकारस्य स्थितिः वर्तते एवमस्ति। पुरुषव्यत्ययः। पुरुष इत्युक्ते तत्र प्रथम पुरुष, मध्यम पुरुष, उत्तम पुरुष एतेषां तत्र ग्रहणं वर्तते। यदा अधासवीरैर्दशभिर्वियूयाः, तत्र वस्तुतः वियूयात् इति प्रथम पुरुषस्य तत्र प्रयोगः विधातव्यः, किन्तु अत्र अधासवीरैर्दशभिर्वियूयाः इति मध्यम पुरुषस्य कथनं वर्तते। एवं पुरुषस्य व्यत्ययो वर्तते। एवं परस्मैपदव्यत्ययः। प्रतीपमन्य उर्मिर्युध्यति, अन्वीपमन्य उर्मिर्युध्यति। अत्र युध्यति, युधधातुः आत्मनेपदी वर्तते। युध्यते इति रूपं तस्य भवति। युध्यते, युध्यते, युध्यन्ते, न तु युध्यते, युध्यता, युध्यन्ते। किन्तु अत्र किं जातम्? आत्मनेपदस्य स्थाने परस्मैपदम् अभवत्। तेन प्रतीपमन्य ऊर्मिर्युध्यति, अन्वीपमन्य ऊर्मिर्युध्यति। एवं रूपेण अत्र तादृशी स्थितिः वर्तते। इत्थम् अत्र एतादृशः विचारः सम्पद्यते। अत्र कैयटः किञ्चित् नूतनं वक्ति। कैयटः कथयति, यदा षष्ठीयुक्तश्छन्दसि इति सम्पूर्णं सूत्रं भवति, तदा अत्र इदं सूत्रं तत्र विधिसूत्रत्वेन एतस्य स्थितिः जायते। किन्तु यदा योगविभागः भवति, तर्हि तस्य अर्थः प्रथमस्य योगषष्ठीयुक्तः प्रतिशब्दः छन्दसि संज्ञो भवति। अत्र एवं रूपेण तत्र नियमं विदधाति। ते अत्र अतएव अत्र कैयटः तेन परिभाषा सम्पद्यते। अर्थात् परिभाषा सूत्रं भवति। यावद् इह शास्त्रे कार्यं तच्छन्दसि वा भवति। इह शास्त्रे व्याकरणशास्त्रे
यावत् कार्यं वर्तते छन्दसि तत् विकल्पेन भवति। तत्र अनयैव सिद्धत्वात् बहुलं छन्दसि इत्यादि न वक्तव्यम्। अर्थात अनेनैव सर्वं सिद्ध्यति। फलतः अत्र बहु छन्दसि वा इति यत् कथं वर्तते सर्वत्र या बहुलं छन्दसि इति वर्तते तत् किमर्थं तन्न वक्तव्यम्। एतदर्थश्च व्यत्ययो बहुलम् इत्यत्र योग विभागो न व्याख्याय। अतएव तत्र व्यत्ययो बहुलम् इति योग अत्र अनयैव सिद्धता इति सूत्रमपि न वक्तव्यम्। योग विभागो अत्र न व्याख्येयः। उभयत्र विभाषा चेयं गेया। इं विभाषा अत्र वा छन्दसित्यत्र वर्तते। उभयत्र विभाषा। अत्र तिस्रः विभाषा भवन्ति। प्राप्ति विभाषा, अप्राप्ति विभाषा, प्राप्ताप्राप्ति विभाषा। इयं तत्र प्राप्ताप्राप्ति विभाषा वर्तते। एवम् अत्र विचारः वर्तते। सुपां व्यत्ययः इत्यत्र कर्मणि द्वितीय इत्यादि नियमस्य विकल्पनात् अनियमोऽपि छन्दसि भवति इति सुपां व्यत्यय सिद्धिः। अर्थात् कर्मणि द्वितीय इत्यादि सूत्राणि तत्र नियमसूत्राणि सन्ति। तत्र नियमस्य विकल्पनात् अनियमोऽपि छन्दसि भवति। नियमस्य विकल्पनात् अनियमोऽपि छन्दसि भवति। अतएव तत्र सुपां व्यत्यय सिद्धिः इति यत्र कथनं वर्तते। कालव्यत्ययः इत्युक्ते कालस्य व्यत्ययः कथं भवेत्? कालव्यत्ययेन किं जायते? अत्रोच्यते कालव्यत्यय इत्यनेन कालविहितप्रत्ययव्यत्ययः इत्यर्थः। यस्मिन् काले यः प्रत्ययः विधीयते तस्य व्यत्ययः भवति इत्यर्थः। अनेन तत्र कथितम्। अत्र उभयत्र विभाषा इति विषये नागेशभट्टः किञ्चित् प्रतिपादयति। यत्र यत्र अस्या उपस्थितिः ते केचित् प्राप्तविभाषारूपाः। यत्र यत्र अस्याः उपस्थितिः ते केचित् प्राप्तविभाषारूपाः केचित् अप्राप्तभाषारूपाः इति पर्यवसिति भावः। यद्यपि तेषु विधिषु नित्यं प्राप्तेषु छन्दसि वा इत्यनेन सर्वापि प्राप्तविभाषैः। अर्थात यद्यपि विधिषु नित्यं प्राप्तेषु सर्वे विधयः नित्याः प्राप्ता भवन्ति। छन्दसि वा इत्यनेन सर्वापि विधि तत्र प्राप्तिभाषा प्राप्तस्य विभाषा अत्र वर्तते। विकल्पस्थितिः वर्तते। तथापि अस्य विकल्पविधेः व्यत्ययमात्रपर्यवसन्नतया अयं विधिः यः वर्तते तत्र व्यत्ययमात्रपर्यवसन्नतया व्यत्ययमात्रपर्यवसन्ना वर्तते। केवलं व्यत्ययं विदधाति इत्यर्थः। अतः अस्तेव तत्सम्बद्धः प्राप्तिविभाषा अत्र भवितुमर्हति। अत्र उभयत्र विभाषा इति कथनं वर्तते। एवं कश्चन व्याख्यानं किञ्चित् व्याख्यानम् एतस्य सञ्जातम्। अधुना अपरं सूत्रं वर्तते यस्य व्याख्यानं करणीयमस्ति। तच्च सूत्रमस्ति अत्र यस्मात् प्रत्यय विधिस्तदादि प्रत्ययङ्गम्। यथा भवन्तः जानन्ति सर्वेषु सूत्रेषु भाष्यग्रन्थः नास्ति। अतएव यूस्त्राख्यौ नदी इत्यस्य अनन्तरं नेङ्गस्थानवस्त्री वामि गितिरस्वश्च शेषो घसखि प्रतिसमास एव एते सूत्रेषु भाष्यग्रन्थः नास्ति। अनन्तरं षष्ठीयुक्तच्छन्दसि वा इत्यत्र भाष्यग्रन्थः यस्य विचारः अधुनैव सञ्जातः। अनन्तरं ह्रस्वं लघु संयोगे गुरु दीर्घं च एतेषु सूत्रेषु अपि भाष्यग्रन्थः नास्ति। अनन्तरं वर्तते यस्मात् प्रत्यय विधिस्तदादि प्रत्ययेङ्गम्। एतत् सूत्रम् अङ्गसंज्ञा विधायकं सूत्रं वर्तते। अत्र यस्मात् प्रत्ययो विधीयते धातुर्वा प्रातिपदिकात् तदादि शब्दस्वरूपं प्रत्यये परतः अंगसंज्ञं भवति इति सूत्रार्थः कैयट ग्रन्थे तत्र लिखितः वर्तते। सिद्धान्तकौमुद्यां लघु सिद्धान्तकौमुद्यां तत्र तावत् यः प्रत्ययो यस्मात् क्रियते तदादि शब्दस्वरूपं तस्मिन् अंगं स्यात्
एवं तत्र वृत्तिः कृता वर्तते तस्य सूत्रस्य। अत्र यस्मात् प्रत्ययः विधीयते, यस्मात् धातोर्वा प्रातिपदिकात् वा प्रत्ययः विधीयते तदादि तत्प्रकृतिः आदिः आद्यवयवः यस समुदायस्य तादृशः प्रकृति प्रत्यय विशिष्ट समुदाय तदादिपदेन क्रियते। तदादि शब्दस्वरूप प्रत्यये परतः, यह प्रत्यय यस्मात् कृतः वर्तते धातोः प्रातिपदिकात् वा सः प्रत्ययः तस्मिन् प्रत्यये परे पूर्वस्य अव्यवहित पूर्वस्य अंगसंज्ञा भवति। अत्र इत्थं क्रियमाणे अत्र उदाहरणं दत्तं, तत्र काशिकाकारेण कर्ता हर्ता करिष्यति हरिष्यति, तो करिष्यति इत्यावत् तावत् विचारणीयं वर्तते, येन सम्यक्तया बोधः भवतु वरेत्। अत्र क्री धातोः तत्र लट् लकारः अनुबन्धलोपः तिप् प्रत्ययः प्रीति इति भवति। अत्र प्राप्तं शपं प्रबाध्य शतासि लृटु इति सूत्रेण स्य प्रत्ययः क्री स्यात् इति भवति। स्य इति सार्वधातुक संज्ञायां जातायाम् अत्र आधातुक षेट् बलादि सूत्रेण इडागमे सति अनन्तरम् अत्र तर्हि सार्वधातुकार्धत्वेन गुणि कृते करिष्यति इति भवति। अत्र करिष्य इत्यस्यापि अंगसंज्ञा भवतु। कथं? या प्रत्ययः तिप् प्रत्ययः यस्मात् क्रियते, क्री धातुः क्रियते तदादि शब्दस्वरूपं करिष्य इति भवति। तस्मिन् प्रत्यये ति इति प्रत्यये परे करिष्य इति समुदायस्य तत्र अंगसंज्ञा भवति। एतस्य अंगसंज्ञायाः फलमत्र उत्तम पुरुषे भवति। मि इति परे करिष्यामि इति भवति। अतो दीर्घो य इति सूत्रेण अत्र दीर्घे सति करिष्यामि करिष्यामः करिष्यामि इति जायते। एवमेव अत्र अंगसंज्ञायां जातायाम् अत्र सुपिच इत्यनेन रामाभ्याम् इत्यादिषु तत्र दीर्घः भवति इति तस्य फलं वर्तते। अत्र यः प्रत्ययः भ्याम् इति प्रत्ययः अस्मात् क्रियते, राम इति शब्दात् क्रियते, तदादिशब्दस्वरूपं रामभ्याम् इति तस्मिन् भ्याम् इति प्रत्यये परे तावत् तत्र राम इत्यस्य अंगसंज्ञा भवति। तेन अदन्तम् अङ्गम् आदाय सूच्य इति सूत्रेण दीर्घे सति रामाभ्याम् इति सिद्ध्यति। एवम् एतस्य प्रकारः। अत्र कश्चन विचारः भवति भाष्यकारेण। अत्र यस्मात् प्रत्ययविधि यस्मात् इति ग्रहणस्य का आवश्यकता वर्तते? केवलं प्रत्ययविधि इत्येव उच्यते। प्रत्ययविधि यः भवति स कस्मात् कस्याश्चित् प्रकृतेः भवति। प्रत्ययविधिः यः भवति कस्याश्चित् प्रकृतेः भवति। प्रकृतिश्च तत्र क्वचित् प्रातिपदिकं क्वचित् धातुः। अतः स्वयमेव यस्मात् इत्यस्य अर्थस्य लाभः स्यात्। अत्र यस्मात् इति ग्रहणं किमर्थम् इति प्रश्नः भवति। एतस्य उत्तरं भवति यस्मादिति व्यपदेशाय। यस्मादिति व्यपदेशाय नाम व्यवहाराय, एतादृश व्यवहारः भवति। एतस्य तत्र व्याख्यानं कैयटः विदधाति यस्मात् संगीनः इति शेषः। यस्मात् इत्यनेन संगीनः, यस्मात् संगीनः प्रत्ययविधि इति तात्पर्यं भवति। व्यपदेशः नाम व्यवहारः। तो सति ही यस्मात् इत्यस्मिंस्तदादि इत्यनेन संगी निर्देष्टुं शक्यते नान्यथा। यस्मात् तदादि यस्मात् प्रत्यय विधि इत्यत्र तदादि शब्दः अपि वर्तते। यस्मात् प्रत्यय विधि तदादि
यस्मात् इति न स्यात् तर्हि तदादित्यनेन संज्ञिनः निर्देशः सम्यक्तया न भवितुमर्हति। यस्माद्दे तो यस्मादिति लिखितं वर्तते, यस्मादिति व्यपदेशात् इति वर्तते। अतएव कैयटः प्रसति हि यस्मादिति अस्मिंस्तदादि इत्यनेन संज्ञि निर्देष्टुं शक्यते। अर्थात तदादे तादृशं ग्रहण यस्मात् तृतीय विधि तदादि शब्दस्वरूपं यत् भवति तादृशस्य शब्दस्वरूपस्य ग्रहणाय अत्र यस्मात् इति आवश्यकं वर्तते इति तात्पर्यं वर्तते। अन्यथा तादृशस्य तस्य ग्रहणं न स्यात्। परामृष्टव्य संज्ञि अनिर्देशे तत् इति परामर्शाभावात् तदादि इत्यसम्बद्धमेव स्यात्। यस्य संज्ञिनः परामर्शः करणीयः, यस्य संज्ञिनः परामर्शः करणीयः तस्य एव चेत् निर्देशः न स्यात् तर्हि तत् इति पदेन कस्य ग्रहणं भवेत्? जो तदादि तत् आदि ही आद्यवयवः यस्य, तो तत् इति पदेन कस्य ग्रहणं स्यात्? यदा यस्मात् तदा तत्, अनयोः तत्र सम्बन्धः। यस्मात् तत्, यस्मात् विहितः तत् पदेन तस्य ग्रहणम् इति तदादि इति सूत्रं स्यात्। अतएव अत्र उक्तं वर्तते परामृष्टव्य संज्ञिनः अनिर्देश। यस्य संज्ञिनः परामर्शः करणीयः सः संज्ञी भवति परामृष्टव्यः। तो परामृष्टव्यः अत्र संज्ञिनः निर्देशः चेन्न भवेत् तर्हि अत्र तत् इति पदेन परामर्शः न भवितुमर्हति इति कृत्वा अत्र यस्मात् इत्यस्य ग्रहणं भवति। तेन तदादित्येन तत्पदेन तस्याः प्रकृतेः ग्रहणं भवति। तर्हि तादृशः समुदायः प्रकृते विशिष्टः गृह्यते। तस्मिन् समुदाये प्रत्ययपरे पूर्वभागस्य प्रकृतिमात्रस्य यत्र तत्र क्वचन वर्तते तादृशः विकरणप्रत्ययः तद्विशिष्टः यः समुदायः सोऽपि तदादित्वेन गृह्यते। तत्र तिवादि प्रत्यये परे अस्मादेव तस्यापि ग्रहणं भवति। अतएव केवलं प्रकृतिमात्रस्यापि अङ्गसंज्ञा भवति। एवमेव तत्र विकरणप्रत्ययविशिष्टसमुदायस्यापि अङ्गसंज्ञा भवति। यदि अंगसंज्ञिनः विषये तत्र पक्षद्वयम् इति वक्तुं शक्यते। इत्थम् अत्र विचारः सञ्जातः। अग्रे अस्ति प्रत्ययग्रहणं किमर्थम्? यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेऽङ्गम्। तत्र प्रकृतेः प्रत्ययस्य विधानं भवति किल। यदा प्रकृतेः प्रत्ययस्य विधानं भवति प्रत्ययस्य स्वयमेव ज्ञानं स्यात्। प्रत्ययग्रहणस्य का आवश्यकता? यस्मात् विधिः, यस्मात् प्रकृतेः प्रकृतिस्वरूपात्। यस्मात् इति तत्र प्रकृतिशब्दः तत्र स्त्रीलिङ्गः इति प्रकृतिबुद्ध्या यस्मात् प्रातिपदिकात् यस्मात् धातोः इत्यर्थः। प्रकृतिविशेषात् धातोर्प्रातिपदिकात् वा एवं वक्तुं शक्यते। तत्र प्रकृतेः प्रातिपदिकात् रूपात् प्रकृतिस्वरूपात् तत्र केषां विधानं भवति? सुप्रत्ययानाम् अथ च स्त्रीप्रत्ययानाम् अथ च तद्धितप्रत्ययानां विधानं भवति। तत्र प्रकृतिविशेषात् धातोः केषां विधानं भवति? तिङां विधानं भवति। कृत्यसंज्ञकप्रत्ययानां विधानं भवति। एवमेव कृतसंज्ञकानां प्रत्ययानां विधानं भवति। केषाञ्चित् सनादिप्रत्ययानां विधानं भवति। केषाञ्चित् सनादिप्रत्ययानां तत्र प्रातिपदिकात् विधानं भवति। एवं काचन पद्धतिः वर्तते प्रत्ययविधानस्य। एवं न कापि एवं भूता प्रकृतिः यस्मात् प्रकृतिविशेषात् तत्र प्रत्ययस्य विधानं न भवेत् इति कृत्वा यस्मात् विधिः तदादि प्रत्ययविधिः तत्र प्रत्ययग्रहणं प्रत्यय स्वयमेव ग्रहणं स्यात्। किमर्थं तत्र स्थितिः वर्तते? अत्रोच्यते यस्माद् विधिस्तदादि प्रत्ययेऽङ्गम् इति यत् उच्यमाने। यस्मात् विधिस्तदादि प्रत्ययेऽङ्गम् अर्थात् प्रत्यय
यस्मात् प्रत्यय विधि इत्यत्र विधि विधि शब्दात् पूर्वं यत् प्रत्यय शब्दः वर्तते तस्य विषये चिन्तनमस्ति। यस्मात् विधिस्तदादि प्रत्ययम् इत्येव सूत्रस्वरूपं स्यात् इति यत् उच्यमाने केवलम् एतावत् मात्रस्य उच्चारणेन स्त्री ईयति इत्यत्र स्त्रीयति इति स्यात्। कथं स्यात्? स्त्री शब्दः तत्र सुप्रत्ययः वर्तते, तस्य इत्संज्ञायां जातायाम् इति स्वमात्रस्य अत्र लोभः भवति। हलिङ्गावदुर्घास्य इत्यस्य कृतं हलिसूत्रे तेन स्त्री ईयति इति स्त्री ईयति इति सिद्ध्यति। अत्र प्रत्ययग्रहण न क्रियते, तत्र अत्र किं स्यात्? स्त्री शब्दात् शु शब्दस्य तल्लोपस्य च विधिरस्ति। अत्र अंगसंज्ञा स्यात्। अंगसंज्ञायां जातायाम् अत्र स्त्री इति शब्दस्य अत्र भवसंज्ञा स्यात्। अत्र भवसंज्ञायां जातायाम् अत्र किं स्यात्? स्त्री इति घटकस्य ईकारस्य अत्र यस्येति च इत्यरूपेण तत्र लोपः प्रसज्येत। तस्मात् हेतोः अत्र स्त्रीयति इति रूपस्य स्थितिः भवितुमर्हेत्। अत्र एवं अत्र स्थितिः भवति। स्मात् हेतोः अत्र प्रत्ययग्रहणं क्रियते। प्रत्ययग्रहण क्रियमाणे अत्र दोषः न भवति। कथं दोषः न भवति? प्रत्ययग्रहणं क्रियमाणे सति अत्र यस्मात् प्रत्ययविधि अत्र स्त्री शब्दात् ईयति इति प्रत्ययः नास्ति। तस्मात् हेतोः तस्मिन् परे स्त्री इत्यस्य भवसंज्ञा न स्यात्, यथेत इकारस्य लोपः न स्यात्। स्त्री ईयति इत्येव रूपं तत्र भवति, एव रूपेण प्रमाणितम्। अतएव अत्र उच्यते ईयति इति विषये इदं शब्दात् परिमाणे वतु प्रत्ययः वकारस्य स्थाने अत्र घ इति आदेशः भवति, तस्य इ आदेशः भवति। इदमः स्थाने अत्र ईश इति आदेशः भवति। पुङित्वा तत्र ङीप् कृते सति अत्र ईयति इति रूपं जायते। एवं ईयति इति शब्दस्य व्युत्पत्तिः प्रदीपकारः अत्र प्रतिपादयति। स्त्री शब्दात् सु शब्दस्य तल्लोपस्य च विधि अस्ति इति अंगसंज्ञा भवसंज्ञा च स्यात्। अंगसंज्ञा द्वय निमित्तात्र यस्येति चेत् लोपः प्रसज्येत इति कथनस्य आशयः तत्र वर्तते। यदा प्रत्ययग्रहणे क्रियते तदा अत्र एतस्य अंगसंज्ञा ईयति इति परे न भवेत्, यतोहि तस्मिन् परे भवति। अतः अत्र अंगसंज्ञा यदा संज्ञा न स्यात् तर्हि भसंज्ञा न स्यात्, अत्र यस्येति लोपाधिकार्यं न भवति इति तात्पर्यम्। एवं अत्र विचारः जातः। अधुना तत्र प्रश्नः भवति यस्मात् प्रत्यय विधि इत्यत्र विधिग्रहणस्य का आवश्यकता वर्तते इति प्रश्नः। अथ विधिग्रहणं किमर्थम्? यस्मात् प्रत्ययः इत्यत्र विधीयते इत्येव स्यात्। यस्मात् प्रत्ययः तदादि प्रत्ययङ्गम् इति सूत्रस्य स्वरूपं भवेत्। भाष्यकारः कथयति यस्मात् प्रत्ययस्तदादि प्रत्ययङ्गं केवलम् इत्येवमेव सूत्रस्वरूपम् उच्यते। तर्हि दधि अधुना मधु अधुना अत्र दोषः स्यात्। विधिग्रहणं यस्मात् प्रत्ययः इत्येव स्वरूपं भवति। यस्मात् प्रत्ययः तदादि प्रत्ययम्। अत्र किमस्ति? अत्र दधि अधुना मधु अधुना इति स्वरूपं वर्तते। अत्र किमस्ति?
अधुना इति प्रत्ययः एव वर्तते। स च इदं शब्दः सप्तम्यन्तात् कालवाचिनः स्वार्थे अधुना इति प्रत्ययः भवति। अधुना इति सूत्रम् एव वर्तते। दधु अधुना मधु अधुना इत्यत्र विधि शब्दः न क्रियते। दधि शब्दात् अत्र दधि शब्दस्य अनन्तरम् अधुना इति शब्दः मधु शब्दस्य अधुना इति प्रत्ययः। यस्मात् प्रत्ययः यस्मात् परे प्रत्ययः भवति तदादि शब्दस्वरूपं दधि अधुना इति स्यात्। अधुना इति प्रत्यय परे दधि इत्यस्य अंगसंज्ञा स्यात्। तर्हि दधि अधुना मधु अधुना इत्यत्र अंगसंज्ञा भवेत्। किं स्यात् अत्रापि अधुना प्रत्ययः यदा यद् वर्तते तत्र अत्र दधि इत्यस्य अंगसंज्ञा स्यात्। तर्हि अंगसंज्ञोद्देशकादिकं यत् कार्यादिकं वर्तते तस्य अत्र प्राप्तिः स्यात्। तस्मात् हेतोः अत्र विधिग्रहणं क्रियते यस्मात् प्रत्यये। अत्र अधुना इति प्रत्ययः अत्र दधि शब्दात् न विहितः अपि तु इदं शब्दात् विहितः। फलतः अत्र इदं शब्दस्य अधुना इति प्रत्ययपरं संज्ञा भविष्यति, दधि शब्दस्य न भविष्यति तात्पर्यम्। विधिग्रहणे क्रियमाणे न दोषो भवति। तदेतत् प्रत्ययग्रहणे विधिग्रहणे सम्बोधितेन क्रियते सन्नियोगः। यदा अत्र प्रत्ययग्रहणं भवति विधिग्रहणं चत्र भवति। यस्मात् प्रत्ययविधि एतेन समुदितेन किं भवति संयोगः क्रियते। यस्मात् यः प्रत्ययः विधीयते तदादि शब्दस्वरूपं तस्मिन् अंगसंज्ञं भवति। इति सूत्रस्य अर्थस्य स्वरूपं भवति। एवं अतएव भाष्यकारः सूत्रस्य सम्यक् अर्थं प्रतिपादितवान्। यस्मात् यः प्रत्ययः विधीयते तदादि तस्मिन् अंगं भवति। तस्यैव एतस्यैव तत्र स्वरूपम् आदाय ये तत्र वृत्तिलेखकाः वर्तन्ते भट्टोजीदीक्षितः प्रभृतयः ते यस्मात् तृप्यते यः प्रत्ययः यस्मात् क्रियते तदादि शब्दस्वरूपं तस्मिन् अंगं स्यात् इति सूत्रस्य वृत्तिः तैः समाश्रिता। इत्थम् अत्र विचारः वर्तते। अत्रैव तदादिग्रहणं किमर्थम् इत्यस्यापि चिन्तनम् अस्ति। अत्र तदादिग्रहणं किमर्थं कृतं वर्तते। केवलं सूत्रस्वरूपम् एतदेव यस्मात् प्रत्यय विधिः प्रत्ययङ्गम्। तदादिग्रहणं किमर्थम्। वार्तिककारः एतस्य विषये कथयति। अंगसंज्ञायां तदादिग्रहणं स्यादिनुमर्थम्। अत्र अंगसंज्ञा विषये यत् तदादिग्रहणं कृतं वर्तते तर्हि स्या इत्यस्य अर्थः स्यादि अर्थात् स्या प्रभृतयः ये विकरणप्रत्ययाः तद्विशिष्टस्य अंगसंज्ञा विधानाय अत्र स्या इति ग्रहणं स्यादि इति तत्र तदादिग्रहणं भवति। एवं नु विशिष्टस्यापि तत्र अंगसंज्ञा स्यात्। एतदर्थम् अत्रापि तदादिग्रहणं क्रियते। अंगसंज्ञायां तदादिग्रहणं क्रियते स्याद्यर्थं नुमर्थं च। स्याद्यर्थं तावत् करिष्यावः करिष्यामः। अत्र करिष्य इति समुदायस्य अंगसंज्ञायां जातायाम् अतो दीर्घः तेन दीर्घा भवति तेन करिष्यावः करिष्यामि इति भवति। नुमर्थं कुण्डानि वनानि अर्थात् कुण्ड शब्दात् वन शब्दात् जस् विभक्ति जसोसु शी इति भवति। एवमेव अत्र तत्र कुण्ड इति जायते। अत्र नपुंसकस्य जलसाहित्येन नुमागमः भवति। तो नुम् कस्य भवति अदन्तस्य भवति। अदन्तः वर्तते अत्र कुण्ड इति वन इति तत्र नुमिसति कुण्डन वनन इति जायते। अत्र यदा अत्र तदादिग्रहणं क्रियते तर्हि तादृश समुदायः कुण्डन वनन इति भवति।
तदा अत्र किं जायते? अत्र नुम् विशिष्टस्य अत्र अत्र किं भवति? अंगसंज्ञा भवति। अंगसंज्ञायां जातायाम् अत्र सर्वनामश्च सम्बोधितेन दीर्घे सति कुण्डानि वनानि इति भवति। अत्र तदादि न स्यात् चेत् तर्हि नुम् परादि स्यात्। तत्र सुपिचै इत्यनेनैव दीर्घस्य तेन कुण्डानि वनानि इत्यत्र दोषः दधीन इत्यादौ अनकारं तत्त्वात् तत्र सिद्धिः न स्यात्। पूर्वान्त पक्षे तत्र सामान्य इत्यादिवत् तत्र सिद्ध्यति। एवमर्थम् अत्र नुमर्थं स्याद्यर्थं च अत्र आवश्यकता वर्तते। एतदर्थम् अत्र कृतं वर्तते। एवं अत्र प्रदीपकारः एतस्य विषये वदति। विकरणान्तस्य अंगसंज्ञां सत्यां तन्निबन्धनम् अतो दीर्घो ञै इति सूत्रेण दीर्घं भवति। अन्यथा पापाव इत्यादौ एव स्यात्। पापाव इत्यत्र स्यात्। पय धातोः यङ्लुगन्तस्य वलि लोपे लोवर्वलि इति यलोपे दीर्घत्वे च रूपमित पापाव इति भवति। एवमत्र समाहितं तत्र प्रदीपकारेण। एवेव मित् सुटो रूपसंख्यानम्। मित् विषये मित् विशिष्टस्य सुट् विशिष्टस्यापि तत्र करणार्थम् अत्र तदादिग्रहणं कृतं वर्तते। तत्र मित्वतः सुट्वतश्चोपसंख्यानं कर्तव्यम्। मित्वतः अर्थात् मित् भवति यदा रुधादिगणे रुदादिभ्यः श्नम् इत्यनेन श्नम् प्रत्ययः भवति। स च मित् वर्तते। अन्त्यात् अचः परः मित् भवति। मित्योन्त्यात् परः इति सूत्रस्य नियमनात् तेन भिद् धातोः छिद् धातोः अत्र भिघटकस्य विघटकात् इकारात् अनन्तरं तत्र श्नम् भवति। तेन भि श्नम् द छि अश्नम् द इति भवति। अनुबन्धलोपे सति भिनद् छिनद् इति रूपं जायते। तेन भिनत्ति छिनत्ति इति रूपं जायते। अत्र भिनत् इति विशिष्टस्य समुदायस्य अंगसंज्ञार्थम् अत्र तदादिग्रहणम् आवश्यकं वर्तते। एवमेव सुट्वतः संपरिभ्यां करोतो भूषणे इति सूत्रेण सुट् तत्र आगमः भवति। तद्विशिष्टस्यापि ग्रहणाय अत्र तदादिग्रहणं कृतं वर्तते। अन्यथा संचस्कर्तुः संचस्करुः इत्यादौ अत्र अंगसंज्ञैव न स्यात्। एतदर्थम् अत्र आवश्यकता एतस्य वर्तते। यतो हि अत्र सुट् विशिष्टस्य समुदायस्य संचस्क्री अतुस् अत्र संचस्क्री इति समुदायस्य अत्र अंगसंज्ञैव न स्यात्। या चस्क्री इति समुदायस्य अंगसंज्ञैव न स्यात्। कथं? यतो हि अतुस् इत्यस्य या अतुस् स्थानिकस्य तस् इति प्रत्ययस्य विधानं यद् वर्तते तत् क्री धातुः वर्तते, न तु तत्र चस्क्री इति। तस्मात् हेतोः अंगसंज्ञैव तस्य न स्यात्। तस्य अंगसंज्ञा विधानाय अत्र आवश्यकता अस्ति एतस्य तदादिग्रहणस्य। तेन तदादिग्रहणे सति संपूर्ण संचस्क्री इत्यत्र चस्क्री इत्यस्य अंगसंज्ञां जातायां सार्धात्कारधातुके सूत्रे गुणे रेफे च कृते सति संचस् तत्र संचस्करतुः संचस्करुः इत्यादि रूपम् अत्र जायते। एवम् एतस्य तात्पर्यम् अत्र विचारितं वर्तते। अत्र
एतस्मिन् विषये कश्चन प्रश्नः वर्तते, आक्षेपः वर्तते। किं पुनः कारणं न सिद्ध्यति? अर्थात् संचस्क्री इत्यत्र संचस्क्री इत्यस्य अंगसंज्ञा कथं न स्यात् चेत् तत्र तदाग्रहणं न क्रियते। तदा उच्यते सुटः बहिरंगत्वात्। बहिरंगत्वात् इत्यस्य किं तात्पर्यम्? बहिरंगात् इत्यस्य तात्पर्यं वर्तते प्रकृति तत्र प्रकृतेः बहिर्भूतत्वात्। अत्र एतस्य तात्पर्यमेव अत्र नागेशभट्टः प्रतिपादयति। सुटो बहिरंगात्, बहिरंगाशुट अंतरंगः गुणः असिद्धं बहिरंगम् अंतरंग इत्युक्तम्। बहिर्भूतोपसर्ग निमित्तत्वात् सुटः बहिरंगत्वम् इति नागेशः व्याख्यातवान्। बहिर्भूतोपसर्ग निमित्तत्वात्, यतो हि सुट बहिर्भूत उपसर्ग निमित्तः वर्तते, अस्माद् हेतोः बहिरंगत्वं तस्य वर्तते। प्रकृति निमित्तं तत्सुट विधानं नास्ति। गुणश्च तत्र अंतरंगः, तर्हि सुटः असिद्धत्वं स्यात्। एवं तस्य सिद्धत्वात् सिद्ध्यते एव अंगत्वम् इति भावः। अंगत्वं स्वतः सिद्ध्यति। पुनः किमर्थम् अत्र एतत् उदाहरणं दत्तं वर्तते? एतस्य विषये भाष्यकारः समादधाति। पक्षत्येतत् संयोगादेर्गुणविधाने संयोगोपधग्रहणं क्रियार्थम्। अर्थात संयोगादेर्गुणविधाने, संयोगादेर्गुणविधाने संयोगोपधग्रहणं क्रियार्थम् अत्र वर्तते इति वार्तिकम् आगतं पूर्वम्। तदर्थम् अत्र यदि संयोगोपधं ग्रहणं क्रियते, संयोगोपधं तत्र ग्रहणं क्रियते, नार्थः संयोगादिग्रहणे, संयोगादिग्रहणं नास्ति। तो यहापि सस्वरतु सस्वरुः संयोगोपधस्य इत्येव सिद्धम्। तो संयोगोपधम् आदाय अत्र सस्वरुः सस्वरतुः इत्यत्रापि संयोगोपधम् आदाय अत्र गुणादिकार्यं भवति। अत्र पुनः तत्र विचारः भवति भवेद् एव अर्थेन नार्थः। अर्थात अत्र इदं च न सिद्ध्यति। अर्थात अत्र संयोगोपध ग्रहणम् अत्र वर्तते सस्वरतुः सस्वरुः इत्यस्य अर्थे तत्र आवश्यकता भवतु नाम, किन्तु संस्करतु संस्करुः एतस्य विषये तु तत् नास्ति। तत्र श्री इति धातुः, तो श्री इति धातुः तस्य सस्वरतुः सस्वरुः इति रूपं भवति। तत्र सकारः धातोरंगं भवति, किन्तु संस्करतुः संश्चकरुः अत्र तु भिन्नं स्वरूपं वर्तते। तत्तु यत् वर्तते तत् उपसर्ग बहिर्भूत उपसर्ग निमित्तत्वं वर्तते सुटि। अतः तस्य ग्रहणं किमर्थं करणं वर्तते? अतः इदं भवेदेव अर्थेन नार्थः। इदं तु न सिद्ध्य संस्कृतो संस्कृतो। प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति? कथं तत्र सिद्धिः तस्य भवितुमर्हति? इयस्तस्य वा ग्रहणं तदादेरवा। अत्र तस्य ग्रहणं भवति, तदादि समुदायस्य ग्रहणं भवति। न चेदं तत् नापि तदादि। अर्थात एतत् प्रकृतिस्वरूपमपि नास्ति, तदादिस्वरूपमपि नास्ति, केवलस्यैव एकस्य सत्त्वात्। तदा उच्यते सिद्धं तु तदाद्यादिवचनात्। सिद्धमेतत् कथं? तदाद्याद्यङ्गसंज्ञं भवति। तदादि तदाद्यादि, तत् आदि आदि इससे वर्तते। तदाद्यादि अंगसंज्ञं भवति। प्रश्नः भवति किमिदं तदाद्यादि इति? तो तस्य आदि तदादि, तदादि आदि यस्य तदिदं तदाद्यादि।
अर्थात तत्प्रकृति आदिभूतम यस्य स तदादि भवति। और तदादि अर्थात सा प्रकृति तदादि यह समुदाय सह आदि यस्य समुदायस्य स तदाद्यादि भवति। अर्थात यथा अत्र किमस्ति यथा करिष्यावः इत्येव भवन्तु अत्र करिष्य इत्यपि तदादि भवति। किन्तु करिष्यति इत्यत्र ति विषये तत्र करिष्य इति तदाद्यदादि भवति। एवं तस्य विवरणं क्रियते। प्रश्नः भवति यः अयं विचारः भवतः कृतः सतर्हि तथा निर्देशः कर्तव्यः, तथा निर्देशापि करणीयः भवति वा? उच्यते न कर्तव्यः। अत्र उत्तरपदलोपः द्रष्टव्यः। अर्थात् तदाद्यादि एव तदादि भवति। कथं? तस्य आदि तदादि यः सा प्रकृति आद्रिय समुदाय स तदादि। तदादि प्रकृति प्रत्यय विशिष्ट समुदाय आदि यस्य आद्यव स तदाद्यदादि एवं भवति। किन्तु अत्र पूर्वपदस्य उत्तरपदस्य लोपः भवति। तेन तत् एव अवशिष्यते। तो सः आदि यस्य तदादि तदादि आदि यस्य तदपि तदादि। तत्र सप्तम्या पूर्वपदस्य उत्तरपदलोपश्च इति सूत्रेण वार्तिकेन अत्र उष्टमुखविमुखं यस्य इति उष्टमुखः, खरमुखविमुखं यस्य इति खरमुखः। एवंवत् अत्र सः आदि इति तदादि तदादि आदि यस्य स तदाद्यदादि। तत्रापि पूर्वपदस्य तदादि इत्यस्य उत्तरपदस्य आदि इत्यस्य लोपे सति तदादि इति रूपं भवति। एवं रूपेण तदाद्यदादि अपि तदादि भवति। फलतः तदाद्यदादि निर्देशकरणस्य आवश्यकता नास्ति। तदादि इत्येव निर्देशः उचितः वर्तते। इत्थम् अत्र व्याख्यानं संज्ञातम् अपरमपि व्याख्यानमेतस्य वर्तते। तस्य विषये पुनः चिन्तनं भविष्यति। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।